त्रैलोक्यलक्ष्मीकपदं प्रबुद्धधत सभाजयित्वा तमनन्ददीपनं सहासलीलेक्षणविभ्रमभ्रुवा संस्पर्शनेनाङ्गकृतां गृहस्थयोः संस्तुत्य ईषत्कुपिता बभाषिरे गोप्योचुः भजतो नु भजन्ते कयेतत्विपर्ययं नो भयांश्च भजन्ते कयेतन्नो ब्रूहि साधुभो श्रीभगवानुवाच मिथो भजन्ति ये सख्य स्वार्थैकान्दोन्द्यमाहिते न तत्र सौहृदं धर्म स्वार्थार्थं तद्धि नान्यथा भजन्त्य भजतो ये वै करुणापितरो यथा धर्मो निरपवादोऽत्र सौहृदं च सुमध्यमाः भजतोऽपि न वै केचिद् भजन्त्य भजतः कुतः आत्मा रामाह्याप्तकामा अकृतज्ञा गुरुद्रुहार्हा नाहं तु सख्यो भजतोऽपि जन्तून् भजाम्यमीशामनुवृत्तिवृत्तये यथा धनो लब्धधने विनष्टे तच्चिन्तयान्यन्निभृतो न वेद एवं मदर्थोत्थितलोकवेद स्वानाभिवो मय्यनुवृत्तये बलाः मया परोक्षं भजदातिरोहितं मा सूयितुम् तत्प्रियं प्रियाः न पारयेऽहं निरवद्य संयुजां स्वसाधुकृत्यं विबुधायुषापि वः या मा भजन् दुर्जरगेह शृङ्खला संहृत्य तत्त्वप्रतियातु साधुना इति श्रीमद्भागवते महापुराणे पारमांस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीसान्त्वनं नाम द्वात्रिंशत्तमोऽध्यायः। प्रविष्टेन गृहीतानां कंठे सनिकडं स्त्रियः यं मन्ये जन्मभस्तावल् विमानशतसङ्कुलं दिवोकसां सदानाम् औत्सुक्यावहृतात्मनां तनोदुन्दुभयो नेतुं निपेतुः पुष्पवृष्टयः जगुर्गन्धर्वपदयः सस्त्रीवास्तर्यशोमलम् वलयानां नूपुराणां पिङ्गिणीनां च योषितां सप्रियानामभूशब्दस्तु मुलो रासमुत्तरे तत्रादिशिशुभेताभिर्भगवान् देवकी सुतः मध्ये मुनीनां कैमानां महामर्कतो यथा